प्रकाशकान्तचिन्मयं प्रसन्नदारुविग्रहं प्रफुल्लफुल्लसुन्दरं पुरीप्रबोधमन्दिरं विषाणुसङ्घशोषणं विशालवैद्यघोषिणम् सहसे गोल लोचनं महाप्रभुं भजाम्यहं परम्पराविमण्डितं तटे वटे मठे महाप्रसाद मज्जितं महानुभावसज्जितं सुवर्णकीर्णनिर्जितं समन्दमन्दहासितं पहण्डिनृच पण्डितं जगद्गुरुं भजाम्यहं त्रिता पपापदासकं त्रिधातु दोषघातकं सुपञ्चभूतशोधकं विषाणुवेग रोधकं नितान्तशान्तिदायकं महातिनाशकारकं सदा महाप्रभुं भजाम्यहं रथे कदापि सत्वरं विचित्रवीर्यमेश्वरं मुखारविन्दसिन्दूरं सगद्गदं सुधासरं महापुराणसत्करं महेश्वरी सघोषहर्ष तत्परं सदाशिवं भजाम्यहं निवास प्रफुल्लपीतसत्पटं समस्तवैष्णवाश्रितं समुद्रकूलनिर्जितं नितान्तशान्तचिद्घनम् घनाघनप्रभायुतं नियन्तृरोगभौतिकं विषग्वरं भजाम्यहं ग्रहे स दर्पहारिणं खगेश यानचारिणं समर्दनं समस्तगोपशासनं सरागराधिकाधवं कृपालुनीलमा नवीनयौवनोज्वलौ भजे निचोलमुज्ज्वलं नियोगभोगभक्षणं वियोगवेगमर्षणं सुपुष्पहार धारिणौ चराचरस्य पारिणं समन्त्रतन्त्रनायकं प्रवीणवेणुवादकं विषाणुभुक्तिदायकं भजे सुखप्रदायकम् इति श्रीप्रदीप्तनन्दशर्मविरचितं श्रीजगन्नाथसप्तकं सम्पूर्णम्